శ్రీరామదూత స్తుతి వినిపిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి. నమామి దూతం రామస్య సుఖదం చ సురద్రుమం పీనవృత్తమహాబాహుం సర్వశత్రునిబర్హణం నానారత్నసమాయుక్త कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च सिक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते अभीष्टं षण्मासा अभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्।